श्रीचन्द्राष्टोत्तरशतनामावलिः। ॐ चन्द्राय नमः। ॐ अमृतमयाय नमः। ॐ श्वेताय नमः। ॐ विधवे नमः। ॐ विमलरूपवते नमः। ॐ विशालमण्डलाय नमः। ॐ श्रीमते नमः। ॐ पीयूषकिरणकारिणे नमः। ॐ द्विजराजाय नमः। ॐ शशधराय नमः। ॐ शशिने नमः। ॐ शिवशिरोगृहाय नमः। ॐ क्षीराब्धितनयाय नमः। ॐ दिव्याय नमः। ॐ महात्मने नमः। ॐ अमृतवर्षणाय नमः। ॐ रात्रिनाथाय नमः। ॐ ध्वान्तहर्त्रे नमः। ॐ निर्मलाय नमः। ॐ लोकलोचनाय नमः। ॐ चक्षुषे नमः। ॐ आह्लादजनकाय नमः। ॐ तारापतये नमः। ॐ अखण्डिताय नमः। ॐ षोडशात्मने नमः। ॐ कलानाथाय नमः। ॐ मदनाय नमः। ॐ कामवल्लभाय नमः। ॐ हंसस्वामिने नमः। ॐ क्षीणवृद्धाय नमः। ॐ गौराय नमः। ॐ सततसुन्दराय नमः। ॐ मनोहराय नमः। ॐ देवभोग्याय नमः। ॐ ब्रह्मकर्मविवर्धनाय नमः। ॐ वेदप्रियाय नमः। ॐ वेदकर्मकर्त्रे नमः। ॐ हर्त्रे नमः। ॐ हराय नमः। ॐ हरये नमः। ॐ ऊर्ध्ववासिने नमः। ॐ निशानाथाय नमः। ॐ शृङ्गारभावकर्षणाय नमः। ॐ मुक्तिद्वाराय नमः। ॐ शिवात्मने नमः। ॐ तिथिकर्त्रे नमः। ॐ कलानिधये नमः। ॐ औषधीपतये नमः। ॐ अब्जाय नमः। ॐ सोमाय नमः। ॐ जैवात्रिकाय नमः। ॐ शुचये नमः। ॐ मृगाङ्काय नमः। ॐ ग्लवे नमः। ॐ पुण्यनाम्ने नमः। ॐ चित्रकर्मणे नमः। ॐ सुरार्चिताय नमः। ॐ रोहिणीशाय नमः। ॐ बुधपित्रे नमः। ॐ मात्रेयाय नमः। ॐ पुण्यकीर्तकाय नमः। ॐ निरामयाय नमः। ॐ मन्त्ररूपाय नमः। ॐ सत्याय नमः। ॐ राजसे नमः। ॐ धनप्रदाय नमः। ॐ सौन्दर्यदायकाय नमः। ॐ दात्रे नमः। ॐ राहुग्रासपराङ्मुखाय नमः। ॐ शरण्याय नमः। ॐ पार्वतीभालभूषणाय नमः। ॐ भगवते नमः। ॐ पुण्याय नमः। ॐ आरण्यप्रियाय नमः। ॐ पूर्णाय नमः। ॐ पूर्णमण्डलमण्डिताय नमः। ॐ हास्यरूपाय नमः। ॐ हास्यकर्त्रे नमः। ॐ शुद्धाय नमः। ॐ शुद्धस्वरूपकाय नमः। ॐ शरत्कालपरिप्रीताय नमः। ॐ शारदाय नमः। ॐ कुमुदप्रियाय नमः। ॐ द्युमणये नमः। ॐ दक्षजामात्रे नमः। ॐ यक्षमारये नमः। ॐ पापमोचनाय नमः। ॐ इन्दवे नमः। ॐ कलङ्कनाशिने नमः। ॐ सूर्यसङ्गाय नमः। ॐ पण्डिताय नमः। ॐ सूर्योद्भूताय नमः। ॐ सूर्यगताय नमः। ॐ सूर्यप्रियपरपराय नमः। ॐ स्निग्धरूपाय नमः। ॐ प्रसन्नाय नमः। ॐ मुक्ताकर्पूरसुन्दराय नमः। ॐ जगदाह्लादसन्दर्शाय नमः। ॐ ज्योतिषे नमः। ॐ शास्त्रप्रमाणकाय नमः। ॐ सूर्याभावदुःखहर्त्रे नमः। ॐ वनस्पतिगताय नमः। ॐ कृतिने नमः। ॐ यज्ञरूपाय नमः। ॐ यज्ञभागिने नमः। ॐ वैद्याय नमः। ॐ विद्याविशारदाय नमः। ॐ गौरभानवे नमः। ॐ चन्द्राय नमः। ॐ अमृतमयाय नमः। ॐ श्वेताय नमः। ॐ विधवे नमः। ॐ विमलरूपवते नमः। ॐ विशालमण्डलाय नमः। ॐ श्रीमते नमः। ॐ पीयूषकिरणकारिणे नमः। ॐ द्विजराजाय नमः। ॐ शशधराय नमः। ॐ शशिने नमः। ॐ शिवशिरोगृहाय नमः। ॐ क्षीराब्धितनयाय नमः। ॐ दिव्याय नमः। ॐ महात्मने नमः। ॐ अमृतवर्षणाय नमः। ॐ रात्रिनाथाय नमः। ॐ ध्वान्तहर्त्रे नमः। ॐ निर्मलाय नमः। ॐ लोकलोचनाय नमः। ॐ चक्षुषे नमः। ॐ आह्लादजनकाय नमः। ॐ तारापतये नमः। ॐ अखण्डिताय नमः। ॐ षोडशात्मने नमः। ॐ कलानाथाय नमः। ॐ मदनाय नमः। ॐ कामवल्लभाय नमः। ॐ हंसस्वामिने नमः। ॐ क्षीणवृद्धाय नमः। ॐ गौराय नमः। ॐ सततसुन्दराय नमः। ॐ मनोहराय नमः। ॐ देवभोग्याय नमः। ॐ ब्रह्मकर्मविवर्धनाय नमः। ॐ वेदप्रियाय नमः। ॐ वेदकर्मकर्त्रे नमः। ॐ हर्त्रे नमः। ॐ हराय नमः। ॐ हरये नमः। ॐ ऊर्ध्ववासिने नमः। ॐ निशानाथाय नमः। ॐ शृङ्गारभावकर्षणाय नमः। ॐ मुक्तिद्वाराय नमः। ॐ शिवात्मने नमः। ॐ तिथिकर्त्रे नमः। ॐ कलानिधये नमः। ॐ औषधीपतये नमः। ॐ अब्जाय नमः। ॐ सोमाय नमः। ॐ जैवात्रिकाय नमः। ॐ शुचये नमः। ॐ मृगाङ्काय नमः। ॐ ग्लवे नमः। ॐ पुण्यनाम्ने नमः। ॐ चित्रकर्मणे नमः। ॐ सुरार्चिताय नमः। ॐ रोहिणीशाय नमः। ॐ बुधपित्रे नमः। ॐ मात्रेयाय नमः। ॐ पुण्यकीर्तकाय नमः। ॐ निरामयाय नमः। ॐ मन्त्ररूपाय नमः। ॐ सत्याय नमः। ॐ राजसे नमः। ॐ धनप्रदाय नमः। ॐ सौन्दर्यदायकाय नमः। ॐ दात्रे नमः। ॐ राहुग्रासपराङ्मुखाय नमः। ॐ शरण्याय नमः। ॐ पार्वतीभालभूषणाय नमः। ॐ भगवते नमः। ॐ पुण्याय नमः। ॐ आरण्यप्रियाय नमः। ॐ पूर्णाय नमः। ॐ पूर्णमण्डलमण्डिताय नमः। ॐ हास्यरूपाय नमः। ॐ हास्यकर्त्रे नमः। ॐ शुद्धाय नमः। ॐ शुद्धस्वरूपकाय नमः। ॐ शरत्कालपरिप्रीताय नमः। ॐ शारदाय नमः। ॐ कुमुदप्रियाय नमः। ॐ द्युमणये नमः। ॐ दक्षजामात्रे नमः। ॐ यक्षमारये नमः। ॐ पापमोचनाय नमः। ॐ इन्दवे नमः। ॐ कलङ्कनाशिने नमः। ॐ सूर्यसङ्गाय नमः। ॐ पण्डिताय नमः। ॐ सूर्योद्भूताय नमः। ॐ सूर्यगताय नमः। ॐ सूर्यप्रियपरपराय नमः। ॐ स्निग्धरूपाय नमः। ॐ प्रसन्नाय नमः। ॐ मुक्ताकर्पूरसुन्दराय नमः। ॐ जगदाह्लादसन्दर्शाय नमः। ॐ ज्योतिषे नमः। ॐ शास्त्रप्रमाणकाय नमः। ॐ सूर्याभावदुःखहर्त्रे नमः। ॐ वनस्पतिगताय नमः। ॐ कृतिने नमः। ॐ यज्ञरूपाय नमः। ॐ यज्ञभागिने नमः। ॐ वैद्याय नमः। ॐ विद्याविशारदाय नमः। ॐ गौरभानवे नमः। ॐ चन्द्राय नमः। ॐ अमृतमयाय नमः। ॐ श्वेताय नमः। ॐ विधवे नमः। ॐ विमलरूपवते नमः। ॐ विशालमण्डलाय नमः। ॐ श्रीमते नमः। ॐ पीयूषकिरणकारिणे नमः। ॐ द्विजराजाय नमः। ॐ शशधराय नमः। ॐ शशिने नमः। ॐ शिवशिरोगृहाय नमः। ॐ क्षीराब्धितनयाय नमः। ॐ दिव्याय नमः। ॐ महात्मने नमः। ॐ अमृतवर्षणाय नमः। ॐ रात्रिनाथाय नमः। ॐ ध्वान्तहर्त्रे नमः। ॐ निर्मलाय नमः। ॐ लोकलोचनाय नमः। ॐ चक्षुषे नमः। ॐ आह्लादजनकाय नमः। ॐ तारापतये नमः। ॐ अखण्डिताय नमः। ॐ षोडशात्मने नमः। ॐ कलानाथाय नमः। ॐ मदनाय नमः। ॐ कामवल्लभाय नमः। ॐ हंसस्वामिने नमः। ॐ क्षीणवृद्धाय नमः। ॐ गौराय नमः। ॐ सततसुन्दराय नमः। ॐ मनोहराय नमः। ॐ देवभोग्याय नमः। ॐ ब्रह्मकर्मविवर्धनाय नमः। ॐ वेदप्रियाय नमः। ॐ वेदकर्मकर्त्रे नमः। ॐ हर्त्रे नमः। ॐ हराय नमः। ॐ हरये नमः। ॐ ऊर्ध्ववासिने नमः। ॐ निशानाथाय नमः। ॐ शृङ्गारभावकर्षणाय नमः। ॐ मुक्तिद्वाराय नमः। ॐ शिवात्मने नमः। ॐ तिथिकर्त्रे नमः। ॐ कलानिधये नमः। ॐ औषधीपतये नमः। ॐ अब्जाय नमः। ॐ सोमाय नमः। ॐ जैवात्रिकाय नमः। ॐ शुचये नमः। ॐ मृगाङ्काय नमः। ॐ ग्लवे नमः। ॐ पुण्यनाम्ने नमः। ॐ चित्रकर्मणे नमः। ॐ सुरार्चिताय नमः। ॐ रोहिणीशाय नमः। ॐ बुधपित्रे नमः। ॐ मात्रेयाय नमः। ॐ पुण्यकीर्तकाय नमः। ॐ निरामयाय नमः। ॐ मन्त्ररूपाय नमः। ॐ सत्याय नमः। ॐ राजसे नमः। ॐ धनप्रदाय नमः। ॐ सौन्दर्यदायकाय नमः। ॐ दात्रे नमः। ॐ राहुग्रासपराङ्मुखाय नमः। ॐ शरण्याय नमः। ॐ पार्वतीभालभूषणाय नमः। ॐ भगवते नमः। ॐ पुण्याय नमः। ॐ आरण्यप्रियाय नमः। ॐ पूर्णाय नमः। ॐ पूर्णमण्डलमण्डिताय नमः। ॐ हास्यरूपाय नमः। ॐ हास्यकर्त्रे नमः। ॐ शुद्धाय नमः। ॐ शुद्धस्वरूपकाय नमः। ॐ शरत्कालपरिप्रीताय नमः। ॐ शारदाय नमः। ॐ कुमुदप्रियाय नमः। ॐ द्युमणये नमः। ॐ दक्षजामात्रे नमः। ॐ यक्षमारये नमः। ॐ पापमोचनाय नमः। ॐ इन्दवे नमः। ॐ कलङ्कनाशिने नमः। ॐ सूर्यसङ्गाय नमः। ॐ पण्डिताय नमः। ॐ सूर्योद्भूताय नमः। ॐ सूर्यगताय नमः। ॐ सूर्यप्रियपरपराय नमः। ॐ स्निग्धरूपाय नमः। ॐ प्रसन्नाय नमः। ॐ मुक्ताकर्पूरसुन्दराय नमः। ॐ जगदाह्लादसन्दर्शाय नमः। ॐ ज्योतिषे नमः। ॐ शास्त्रप्रमाणकाय नमः। ॐ सूर्याभावदुःखहर्त्रे नमः। ॐ वनस्पतिगताय नमः। ॐ कृतिने नमः। ॐ यज्ञरूपाय नमः। ॐ यज्ञभागिने नमः। ॐ वैद्याय नमः। ॐ विद्याविशारदाय नमः। ॐ गौरभानवे नमः। श्रीचन्द्राष्टोत्तरशतनामावलिः। श्रीचन्द्रार्पणमस्तु।